ఓం శ్రీ మహాగణాధిపతి నమ శ్రీ గురుభ్యో నమ మాత్రే నమ గౌరీ దశకం పరమేశ్వరుని పత్ని అయిన గౌరీదేవి ఆశీస్సులు ఉంటే మనకదే పదివేలు ఆ తల్లి కృప మన మీద ఉండాలంటే ఈ గౌరీ దశకం పఠనం ఎంతో ముఖ్యం దీనిని ప్రాతకాలంలో పఠించిన లేదా విన్న దుఃఖ నివారణ జరుగుతుంది జ్ఞానం పెరుగుతుంది సంపదలు లభిస్తాయని పెద్దలు చెప్తున్నారు శుభమస్ మీరు మొదటిసారిగా నా ఛానల్ చూస్తున్నట్టయితే మీరు సబ్స్క్రైబ్ చేసుకుని అందరికీ షేర్ చేసి సహకరించండి నా ఛానల్లో ఆల్రెడీ వివిధ స్తోత్రాలు చేసి పెట్టాను వాటిని విని భగవంతుని కృపకు కండి వివిధ రకాల ప్రయోజనాలను పొందండి థ్యాంక్ యూ శ్రీ గౌరీ దశకం లీలాలబ్ద స్థాపితలుప్తాఖిల లోకా లోకాతీతైర్యోగిరంతిర మృగ్యాం बालादित्या श्रेणीसमानद्युतिपुञ्जां गौरीमम्बा मम्बुरुहा स्थिति प्रत्याहारध्यानसमाधिस्थितिभाजां नित्यं चित्ते निर्वृतिकाष्ठां कलयन्तीं सत्यज्ञानानन्दमयीं तां तनुरूपां गौरीमम्बा मम्बुरुहा चन्द्रापीडानन्दितमन्दस्मितवक्त्रां चन्द्रापीडालङ्कृतनीलालकभाराम् इन्द्रोपेन्द्राध्यर्चितपादाम्बुजयुग्मां गौरीमम्बामम्बुरहाक्षीमहमीडे आदिक्षान्तामक्षरमूर्त्या विलसन्तीम् भूते भूते भूतकदम्बप्रसवित्रीं शब्दब्रह्मानन्दमयीं तां तटिदाभां गौरीमम्बामम्बुरुहाक्षीमहमीडे मूलाधारादुत्थितवीत्याविधिरन्ध्रं सौरं चान्द्रं व्याप्य विहारज्वलिताङ्गीं येयं सूक्ष्मतनुस्तां सुखरूपा गौरीमम्बा मम्बुरुहाक्षी महमीडे नित्यशुद्धो निष्कल एको जगति सः साक्षी यस्या सर्गविधौ संहरणे च विश्वत्राणक्रीडनलोलां शिवपत्नीं गौरीमम्बा मम्बुरुहाक्षीमहमीडे यस्या कुक्षौलीनमखण्डं जगदण्डम् भूयो भूयः प्रादुरभूदुत्थितमेव पत्या सार्धं तां रजताद्रौ विहरन्तीं गौरीमम्बा मम्बुरुहा क्षीमहमीडे यस्यामोतं प्रोतमशेषं मणिमालात् सूत्रे यद्वत् कापि चरं चाप्यचरं च तामध्यात्मज्ञानपदव्यागमनीयाम् गौरीमम्बा मम्बुरुहाक्षी महमीडे नानाकारैः शक्तिकदं बैर्भुवनानि व्याप्य स्वैरं क्रीडति येयं स्वयमेका कल्याणीं तां कल्पलतामानति भाजां गौरीमम्बा मम्बुरुहाक्षी महमीडे आशापाशक्लेशविनाशं विदधानाम् पादां भोजध्यानपराणां पुरुषाणाम् ईशामीशार्धाङ्गहरां तामभिरामां गौरीमम्बामम्बुरुहाक्षीमहमीडे प्रातःकाले भावविशुद्धप्रणिदानात् भक्त्या नित्यं जल्पति गौरी दशकं यः वाचां सिद्धिं सम्पदमग्र्यां शिवभक्तिम् तस्यावश्यं पर्वतपुत्री विदधाति इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमत् शङ्करभगवतः कृतौ गौरीदशकं सर्वं श्रीशिवार्पणमस्तु